లక్ష్మీ లహరి స్తోత్రం. సమున్మీలన్నీలాంబుజ నికరనీరాజితరుచా మపాంగనానాం భంగైర మృతలహరి శ్రేణిమసృణైః హియాహీనం దీనం భృశముదరలనీనం కరుణయా హరిష్యామా సా మామవతు జడ సామాజికమపి సమున్మీలత్వంతః కర్ణకర్ణోద్వారచతురః కరిప్రాణత్రాణ ప్రణయిని దృగంతస్త్వమయీ యమాసామోద్మాద్య ధ్రువిపనియుతగండస్థల గలన్ మదక్లిన్నద్వారో భవతి సుఖసారో నరపతిః ఉరస్యస్య భ్రశ్యత్ కబరబర నిర్యత్సు మనసః పతంతి స్వర్బాలాః స్మరశర పరాధీన మనసః సురాస్తం గాయంతి స్ఫురతి తతనుంగా ధరముఖా స్తవాయం దుఃఖపాతో యదుపరి కృపాతో విలసతి సమీపే సంగీత స్వర మధుర భంగి మృగదృశాం విద్దూరే దానాందద్విరద కల బోధ్యామనినదః బహిర్ద్వారే తేషాం భవతి హయ హేషా కలకలో దృగేషా తే येषामुपरि కమలే దేవి సదయా అగణేరింద్రాద్రైరపి పరమపుణ్యైః పరిచితో జగజ్జన్మస్థాన ప్రళయరచనా విశిల్పని పునః ఉదచ్చత్పీయూషాంబుదిలహరీ లీలామనుహరన్ నపాంగస్తే మందం మమ కలుషద్వృందం దలయతు నమన్మౌలిశ్రీని త్రిపుర పరిపంతి प्रतिलसत् कपर्दव्यावृत्तिस्फुरित फणिफूत्कारचकितः लसत्फुल्लाभोजमन्त्रिमहरणः कोऽपि शरणश्चिरं चेतश्चारी मम भवतु वारीश दुहिदुः प्रबालानां दीक्षा गुरुरपि च लाक्षारुण रुचां नियन्त्री बन्धुकद्युतिनिकर बन्धुकृतिपटुः नृणामन्तर्ध्वान्तं निपीडमपहर्तुं तव किल प्रभातश्रीरेषा चरणरुचिवेषा विजयते प्रभातप्रोन्मीलात् कमलवनसञ्चारसमये शिखाः किञ्चल्कानां विदधति रुजं यत्र मृदुलाः तदेतन्मातस्ते चरणमरुणश्याल्दकरुणां कठोरामृदा मध्वानीं कथमियमिदानीं प्रविशतु स्मितज्योत्स्नामज्ज द्वैज मणिमयूखामृतजरैर निश्चित्तन्ति विश्वं तव विमलमूर्तिं स्मरति यः अमन्दं स्यन्दन्ते वदनकमलदत्या कृतिनो विविक्तौ वैकल्पाः सततमविकल्पा नवगिरः शरौ माया बीजो हिमकरकला क्रान्तशिरसौ विदायोर्ध्वं बिन्दुं स्फुरत्तमिति बीजं जलदिजे जपेद्यः स्वच्छन्दं सहि पुनरमन्दं गजघटाम् अदभ्राम्य दृङ्गैर्मुखरयति वेश्मानि विदुषां स्मरो नामं नामं त्रिजगदभिरामं तव पदं प्रपेदे सिद्धिं या कथमिव नरस्तां कथयतु यया पातं पातं पादकमलयोः पर्वतचरो हरोहारोषाद्द मनुनयति शैलेन्द्र तनयां हरन्तो निःशङ्कं हिमकरकलानां रुचिरतां किरन्तः स्वच्छन्दं किरणमय पीयूषनिकरं विलुम्पन्तु प्रौढा हरिहृदयहारा प्रियतमा ममान्तः सन्तापं तव चरणशोणाम्बुजनकाः मिषन्माणिक्यानां विगलितनिमेषां निमिषता ममन्दं सौन्दर्य तव चरणयोरम्बुदि स्तुते पदालङ्काराणां जयति कलनिक्वानन पटुर उदञ्चन्नुद्यामः स्तुतिवचनलीला कलकलः मणिज्योत्स्ना जालैर्निजतनुरुचां मांसलतया जटालं ते जङ्गायुगलमग भङ्गाय भवतु भ्रमन्ति यन्मध्ये दरदलितशोणाम्बुजरुचां दृशां माला नीराजनमिव विद्यते मुररिपोः हरद् गर्वं सर्वं करिपतिकराणां मृदुतया वृषं बाभिर्दम्भं कनकमयरम्भावनिरुहां लसज्जानुज्योत्स्ना तरणिपरिणध्वं जलदिजे तवोरुद्वन्द्वं न शलयतु भवोरुज्वरभयं
कलक्वानां काञ्चीं मणिगणजटालामदिवहन् वसानः कौसुभं वसनमसनं कौस्तुभरुचां मुनिव्रातैः प्रातः शुचिवचनजातैरतिनुतं नितम्बस्ते बिम्बं हसति नवमम्भारमणैः जगन्मिथ्याभूतं मम निगदतां वेदवचसाम् अभिप्रायो नाद्यावधि हृदयमद्याविशदयाम् इदानीं विश्वेषां जनकमधुरं ते विमृशतो विसन्देहं चेतोजनि गरुडकेतोः प्रियतमे अनल्पैर्वादीन्द्रैर्गणितमहायुक्तिनिवहैर्निरस्ताविस्तारं क्वचिदकलयन्ती तनुमपि असख्यातिख्यादिकचतुरिमाख्यातमहिमा बलग्ने लग्नेयं सुगतमतसिद्धान्तसरणिः निदानं शृङ्गारप्रकर मकरन्दस्य कमले महाने वालम्बो हरिनयन रोलम्बवरयोः निदानं शोभानां निधनमनुतापस्य जगतो जवेनाभीतिं मे दिशतु तव नाभि सरसिजम् गभीरामुद्वेलां प्रथमरसकल्लोलमिलितां विगाढुं ते नाभि विमलसरसीं गौर्ममनाक् पदं यावन्नयस्यत्यः विनिग्मनैव सहसा न हि क्षेमं सूते गुरुमहिमभूतेष्वविनयः कृचौ ते दुग्धाम्बोनिदे कुलशिखमण्डनमने हरे ते सौभाग्यं यदि सुरगिरेश्चित्रमिहं किं त्रिलोकी लावण्य हरणनवलीलानि ययोर्दत्ते भूयः कर्म किल नाथो मधुरिपुः हरक्रोधत्रस्यन् मदन नवदुर्गद्वयतुलां ददत्कोद्वन्द्वद्युति दमनक्षी शादिगुरुतां तवैतद्वक्षो जाद्वितमरवि दक्षा महिले मम स्वान्तद्वान्तं किमपि च नितान्तं गमयतु अनेकब्रह्माण्डस्थिति नियम लीलाविलसिते दयापीयूषाम्भोनिधि सहज सम्भासभवने विदोश्चित्ताया मे हृदयकमले ते तु कमले मनङ्गामन्निस्तार स्मृतिरपि च कोणे निवसतु मृणालीलां लीलाः सहजलवनिम्नां लगयतां चतुर्णां सौभाग्यं तव जननि दोष्णां वदतु कः लुटन्ति स्वच्छन्दं मरकताशिला मां सञ्चलरुचुः श्रुतीनां स्पर्धां ये ददत इव कण्ठे मधुरिपोः अलभ्यं सौरभ्यं कविकुलनमस्या रुचिरता तथापि त्वद्दस्ते निवसदरविन्दं विकसितं कलापे काव्यानां प्रकृतिकमनीयस्तुतिविधौ कृणोत्कर्षादानं प्रतितमुपमानं समजने अनल्पं जल्पन्तु प्रतिहतधियः पल्लवतुलां रसज्ञानां कैव कमले मन्तरयुतु त्रपन्तु श्रीभिक्षां वितरण वशीभूतजगतां कराणां सौभाग्यं तव तुलयितुं तुङ्गरसनाः समाहारः श्रीणां विरचितविहरो हरिदृशां परिहारो भक्तप्रभव भवसन्तापसरणैः प्रहारः सर्वासामपि च विपदां विष्णुदयिते ममोद्वारोपायं तव सपदिहारो विमृशतु कुर्वाणानां मणिगणगृणीनां लवनिमा यदीयाभिर्भाभिर्भजति महिमानं लघुरपि सुपर्वश्रेणीनां जनितपरसौभाग्यविभवास् तवाङ्गुल्यस्था मे तदतु हरि वामे विलसितं तपस्तेपे तीव्रं किमपि परितप्य प्रतिदिनं तव ग्रीवा लक्ष्मी लवपरिचयादाप्तविभवं हरिः कम्बुं चम्बुत्यत वहति पानो किमधिकं वदामस्त्रत्रायं प्रणयवशतोऽस्यै स्पृहयति अबूधप्रत्ययः सकलहरिदुल्लासनविधिर विलीनो लोकानां सहि नयनतापोऽपि कमले तवास्मिन् पीयूषं किरति वदने रम्यवदने कुतो हेतोश्चेतो विदुरयमुदेति जलदेः मुखाम्भोजे मन्दस्मिता मधुर कान्त्या विकसतां द्विजानां ते हीरावलिविहित नीराजनरुचाम् इयं ज्योत्स्ना कापि स्रवद अमृतसन्दोह सरसा ममोद्यद्वारिद्य ज्वरतरुणतापं तिरयतु कुलैः कस्तूरीणां वृषमनिशमाशास्यमपि च प्रभातप्रोन्मीलन् ननिवहरैश्च्युत
चरं वहन्तः सौरभ्यं मृदुगतिविलासा मम शिवं तव श्वासा नासापुट विहितवासा विदधतां कपोले ते दोलायित ललितलोलालकवृते विमुक्ता दम्मिल्लाद विलसति मुक्तावलिरियं स्वकीयानां बन्दीकृत महसमसमनैरिव बलान् निबर्द्योर्ध्वं कृष्टा तिमिरनिकुरम्बैर्विदुकला प्रसादो यस्यायां नमदमितगीर्वाणमुकुट प्रसर्पज्योत्स्नाभिश्चरणतलपीठार्चितविधिः दृगम्बोजं तत्ते गतिहसि तमत्ते भगमने वने लीनै दीनैः कथय कथमीयादाह्य तुलां दुरापादुर्वृत्रैर्दुरिदमने दारणभरा दर्याद्रा दीनानामपुरी दलदिन्दीरवनिभा दहन्ति दारिद्र्यद्रुमकुलमुदारद्रविणदा त्वदीया दृष्टिर्मे जननि दुरदृष्टं दलयतु तव श्रोत्रे फुल्लोत्पल सकल सौभाग्यजयिनी सदैव श्रीनारायण गुणगणोग प्रणयिनी रवैदीनां लीनामीशमवधानातिशयिनी ममाप्येतं वाचां जलधिततनये गोचरयतां प्रभाजालैः प्रभातिक दिनकरा वापननयनं तवेदं केदं मे विघटयतु ताटङ्गयुगलं महिम्ना यस्यायां प्रलयसमयेऽपि क्रतुभुजां जगत्पायं पायं स्वपिति निरपायं तव पतिः निवासो मुक्तानां निबिडतरनीलाम्बुदनिभस्तवायं दम्मिल्लो विमलयतु मल्लोलचनयुगं वृषं यस्मिक्काला गुरुबहुलसा लसौरभ्यनिवहैः पतन्ति श्रीभिक्षार्थिन इव मदान्ता मधुलीह विलग्नौ ते पार्श्वद्यपरिसरे मत्तकरिणौ करोन्नीतैरञ्चन्मणिकलशुमग्दास्य गलितैः निषिञ्चन्तो मुक्ता मणिगणजयैस्त्वां जलकनैर्नमस्यामो दामोदरगृहिणी दारिद्र्यललिताः अये मातर्लक्ष्मी त्वदरुणपदाम्बोजनिकटे लुटन्तं बालं माम विरलाग्लद्वाषजटिलं सुधासेक स्निग्धैरति मसृणमुग्धैः करतलैः स्पृशन्ति मा रोदेरिति वद समाश्वास्यसि कदा रमे पद्मे लक्ष्मी प्रणतजनकल्पद्रुमलते सुधाम्बोधेः पुत्री त्रिदशने कारोपस्थचरणे परे नित्यं मातुर्गुणमयि परिब्रह्ममहले जगन्नाथस्य कर्णय मृदुलवर्णावलिमिमाम्।